हरिः ॐ। ध्येयः सदा सवितृमण्डलमध्यवर्ते नारायण सरसिजासन सन्निविष्टा केयूरबाणमकरकुण्डलबाण किरीटे हारे हिरणमय वपुरघृतशङ्खचक्रः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले ध्यानं समर्पयामि। अध चरणकमले चन्दनं त्वां गन्धर्वा अघणोस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान् निक्षमादमुच्यत। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षदां अक्षण्णमयि मदन्दजव प्रिया अदुःखत हस्तोखत स्वभानवो विप्राणविष्ठयामति ज्योज्जान्वेन्द्रते हरि। अक्षदां समर्पयामि। अहिरिव भोगैः वर्षेति बाहुञ्जाय हेतिं परिबाधमानः हस्तग्नो विषवायुनानि विद्वान् पुमान् पुमाग्नु सम्परिपातु विषवतः। सकल सौभाग्य मांगलिक द्रव्याणि समर्पयामि। अबीरं गुलालं समर्पयामि। अबीरं च गुलालं च जो वा चन्दनमेव च हरिद्रेणार्चितो देवा मदः शान्तिं प्रयच्छ मे। अथ ऋतुकालोद्भव पुष्पं सेवन्तिका बकुलजम्बकपाटलाब्जै पुन्नागजातिकरवीररसाल पुष्पैः बिल्वप्रवाल तुलसीदलमालतीभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भव चरणकमले पुष्पं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः।